Ram Sarvebhyaha. Swagatam to class 17 of learning to chant Srimad Bhagavatam and contemplating. Janmadhyasya gatonvayaditarataschaर्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. Namaste Sarvebhyaha. Apologies for the delay. We had a few issues here. We are beginning now. We will begin with the new verses directly. That is from verse 30 we have to chant and learn. Ekastvameva एकस्त्वमेव एकस्त्वमेव जगदेतत् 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 अमुष्ययत्वम् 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 आद्यन्तयोः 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 पृथगवस्यसि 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 मध्यतश्च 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 सृष्ट्वा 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 गुणव्यतिकरम् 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 निजमाययेदम् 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 नानेव तैः नानेव तैः नानेव तैः अवसितः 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 तदनुप्रविष्टः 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 एकस्त्वमेव जगदेतत् एकस्त्वमेव जगदेतत् एकस्त्वमेव जगदेतत् अमुष्ययत्वम् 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 आद्यन्तयोः पृथक् आद्यन्तयोः पृथक् आद्यन्तयोः पृथक् अवस्यसि मध्यतश्च अवस्यसि मध्यतश्च अवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरम् सृष्ट्वा गुणव्यतिकरम् सृष्ट्वा गुणव्यतिकरम् निजमाययेदम् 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 नानेव तैरवसितः नानेव तैरवसितः नानेव तैरवसितः तदनुप्रविष्टः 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 एकस्त्वमेव जगदेतदमुष्ययत्वम् एकस्त्वमेव जगदेतदमुष्ययत्वम् एकस्त्वमेव जगदेतममुष्ययत्वम् आद्यन्तयोः पृथगवस्यसि मध्यतश्च आद्यन्तयोः पृथगवस्यसि मध्यतश्च आद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरन् निजमाययेदम् सृष्ट्वा गुणव्यतिकरन् निजमाययेदम् सृष्ट्वा गुणव्यतिकरन् निजमाययेदम् नानेव तैरवसितस्तदनुप्रविष्टः
प्रविष्टः नानेव तैरवसितस्तदनुप्रविष्टः नानेव तैरवसितस्तदनुप्रविष्टः एकस्त्वमेव जगदेतदमुष्य यत्त्वम् आद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरन्निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं त्वं वा इदं सदसदीश सदसदीश भवांस्ततोऽन्यः भावांस्ततोऽन्यः माया यदात्म परबुद्धिः परबुद्धिः इयं ह्यपार्था इयं ह्यपार्था यद्यस्य जन्म निधनं निधनं स्थितिरीक्षणं च स्थितिरीक्षणं च तद्वै तदेव तद्वै तदेव वसुकालवत् वसुकालवत् अष्टितर्वोः अष्टितर्वोः त्वं वा इदं सदसदीश त्वं वा इदं सदसदीश भवांस्ततोऽन्यः भावांस्ततोऽन्यः माया यदात्मपरबुद्धिः माया यदात्मपरबुद्धिः बुद्धिरियं ह्यपार्था बुद्धिरियं ह्यपार्था यद्यस्य जन्म निधनं यद्यस्य जन्म निधनं स्थितिरीक्षणं च स्थितिरीक्षणं च तद्वै तदेव वसुकालवदष्टितर्वोः त्वं वा इदं सदसदीश भवांस्ततोऽन्यः त्वं वा इदं सदसदीश भवांस्ततोऽन्यः माया यदात्मपरबुद्धिरियं ह्यपार्था माया यदात्मपरबुद्धिरियं ह्यपार्था यद्यस्य जन्म निधनं स्थितिरीक्षणं च यद्यस्य जन्म निधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदष्टितर्वोः त्वं वा इदं सदसदीश भवांस्ततोऽन्यः माया यदात्मपरबुद्धिरियं ह्यपार्था
समर्था यद्यस्य जन्मनि धनं स्थितिरीक्षणं च तद्वैतदेव वसुकालवदष्टितर्वोः Continue. Next verse also. न्यस्येदं न्यस्येदं न्यस्येदम् आत्मनि जगत् आत्मनि जगत् आत्मनि जगत् विलयाम्बुमध्ये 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 शेषेत्मना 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 निजसुखानुभवः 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 निरीहः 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 योगेन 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 मीलितदृक् मीलितदृग् मीलितदृग् आत्मनिपीतनिद्रः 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 तुर्ये स्थितः तुर्ये स्थितः तुर्ये स्थितः न तु तमः न तु तमः न तु तमः न गुणांश्च युङ्क्षे न गुणांश्च युङ्क्षे न गुणांश्च युङ्क्षे न्यस्येदमात्मनि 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 जगद्विलयाम्बुमध्ये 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 शेषेत्मना निजसुख शेषेत्मना निजसुख शेषेत्मना निजसुख अनुभवो निरीहः अनुभवो निरीहः अनुभवो निरीहः योगेन मीलितदृक् योगेन मीलितदृक् योगेन मीलितदृक् दृगात्मनिपीतनिद्रः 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 तुर्ये स्थितो न तु तमः तुर्ये स्थितो न तु तमः तुर्ये स्थितो न तु तमः न गुणांश्च युङ्क्षे न गुणांश्च युङ्क्षे न गुणांश्च युङ्क्षे न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः शेषेत्मना निजसुखानुभवो निरीहः शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रः योगेन मीलितदृगात्मनिपीतनिद्रः योगेन मीलितदृगात्मनिपीतनिद्रः तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे युङ्क्षे only you are saying, no? Yungshe. युङ्क्षे Yeah. Okay. I think. Yeah. Go ahead. Now whole verse you can repeat. न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रः तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे Good. तस्यैव ते तस्यैव ते
तस्यैव ते वपुरिदं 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 निजकालशक्त्या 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 संचोदित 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 प्रकृतिधर्मणः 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 आत्मगूढम् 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 अम्भस्यनन्त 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 शयनात् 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 विरमत्समाधेः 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 नाभेरभूत् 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 स्वकणिका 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 वटवन्महाब्जम् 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 तस्यैव ते वपुरिदम् तस्यैव ते वपुरिदम् तस्यैव ते वपुरिदम् निजकालशक्त्या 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 संचोदितप्रकृतिधर्मणः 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 धर्मण आत्मगूढम् धर्मण आत्मगूढम् धर्मण आत्मगूढम् अम्भस्यनन्तशयनात् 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 विरमत्समाधेः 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 नाभेरभूत् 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 स्वकणिकावटवन्महाब्जम् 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 तस्यैव ते वपुरिदन्निजकालशक्त्या तस्यैव ते वपुरिदन्निजकालशक्त्या तस्यैव ते वपुरिदन्निजकालशक्त्या संचोदितप्रकृतिधर्मण आत्मगूढम् संचोदितप्रकृतिधर्मण आत्मगूढम् संचोदितप्रकृतिधर्मण आत्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधेः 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 नाभेरभूत् स्वकणिकावटवन्महाब्जम् नाभेरभूत् स्वकणिकावटवन्महाब्जम् नाभेरभूत् स्वकणिकावटवन्महाब्जम् तस्यैव ते वपुरिदन्निजकालशक्त्या संचोदितप्रकृतिधर्मण आत्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधेः नाभेरभूत् स्वकणिकावटवन्महाब्जम्
So today these 4 verses, I will repeat these 4 verses from 30 to 33. एकस्त्वमेव जगदेतदमुष्ययत्वम् आद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरन् निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यः माया यदात्मपरबुद्धिरियं ह्यपार्था यद्यस्य जन्म निधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रः तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तस्यैव ते वपुरिदन्निजकालशक्त्या सञ्चोदितप्रकृतिधर्मण आत्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधेः नाभेरभूत्स्वकणिकावटवन्महाब्जम्.